जाग्रतो दूरमुदैति दैवं तदु सुप्तशतथैवैति दूरं गमं ज्योतिकां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनीषिणो जगे कृणवन्ति विदते कुलीराः जदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु जत्प्रज्ञानमुत चेतो ज्योतिरन्तरमृतं प्रदाशु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं परिगृहीतममृतेन सर्वं येन यज्ञसायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् वृषः सामजो गुङ्खि यस्मिन् प्रतिष्ठिता रत्नाभाविवाराः यस्मिंश्चितगुं सर्वभूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुकारतेरस्वानिव जन्मनुख्यान्नि नीयते वेषु प्रभाजिन इव प्रतिष्ठन् जदजिरञ्जविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपादः भूमिगुं सर्वतस्मिन् तिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्चाभ्यम् उतामृतत्वशेषाणो जदन्नेनाधिरोहति एतावान् स्वमहिमातोज्यायाश्च पुरुषः पादोऽस विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयत्पुरुषः पादोष्येह भवत् पुनः ततो विपङ्गरामशासनानशने अवे ततो विराड जायत विराजो अधिपुरुषः सजातो अकर्षत पश्चात् भूमिमथो पुरः तस्माद् समृतं प्रगदाज्यं पशोस्ताचक्रे वायव्यानारण्याग्राम्याश्च वे तस्माद् सर्वहुतरिचः सामानि जगिरे छन्दागुंसि जगिरे तस्मादजायत तस्मादश्वा अजायन्त जेके चोभयादतः गावो अजगिरे तस्माज्जाता अजावयः तं जगं परैके प्रोक्षन् पुरुषं जातमग्रता तेन देवा अरजन्त साध्यानिकयश्च ते जपुरुषं कलरो परिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरो बाला उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्याकृता ऊरो तदस्य वैश्यः पद्यागुं शूद्रो अजायत चन्द्रमा मनसो जातचक्षो सूर्यो अजायत श्रोत्रावायुश्च प्राणश्च मखादिग्निरजायत नाभ्य आसेदन्तरिक्षगुं तिष्णो देवो समवर्तत पद्यां भूमिर्दिशः श्रोत्रा तथा लोकान् कल्पयन् जपुरुषेण विका देवा जग्यमतन्वदव सन्तोषासिदाभ्यं कृत्वमाशरद्लवे सप्ताशासन्नपरेदश्री सप्त समितः कृताः देवाजजन्तन्वाना अभङ्गन् पुरुषं पशुं जगेन जग्यमयजन्त देवासानि धर्माणि प्रथमान्यासन्नरे अनाथं महिमानः सजन्तजन्त्रपूर्वे साध्याः सन्ति देवाः अभ्यासंकृताः पतिर्वैरदाश्च विश्वकर्मणः समृताग्रेतसुतुष्टाभ्यगद्रुपमेति तन्मतस्य देवत्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तमादित्यवर्णतमसः परस्तात् तमेव विदित्वादिमृत्युमेति नान्यः पन्था विजये जनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति देवाः तस्मिन् भवतु भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुद्राय ब्रह्मै रुद्रं ब्राह्मणं जनयन्तु देवा अग्रे तद्ब्रुवन्ना जस्त्वैरं ब्राह्मणो विद्यालस्य देवा असन्वसु श्रेष्ठ देवलक्ष्मीश्च पत्न्यावो रात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्याप्तं विश्वन्दिकानां मुम्बैकानां सर्वलोकं मैकानाम्